स्मशाने स्वाक्रीडा स्मरः ईशाचा सहचराः चिताभस्माने स्रगपि न करोति परिकरा अमङ्गल्यं शीलं तव भवतु नामैव अखिलं तथापि स्मर्तॄणां वरद परमं मङ्गलमसि वरद परमं मङ्गलमसि मनः प्रत्यक्षिते सविधमवधायात्मनुताः प्रेष्य प्रमदसलिलोत्सङ्गितदशा यदा नोत्याह्लादं हृदयेव निमज्यामितमये दधत्यन्तस्तत्त्वं किमपि अविनस्तकिल भवान् त्वकर्मस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवस्त्वमापस्त्वं व्योमस्त्वमुद्धरणिरात्मा त्वमिति च परिच्छिन्नावेवं त्वयि परियता विभ्रतुगिरं न वेद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीतिस्त्रो वृत्तिस्त्रिभुवनमथो त्रीनपि सुरा नकाराद्यैर्वर्णैस्त्रिभिर्विदधति न विप्रति तुरीयन्ते धाम ध्वनिभिर्वरुन्धानरूपी समस्तं व्यस्तं त्वां शरणदलिनाथोमिति परं भवः सर्वो रुद्राः पशुपतिरथोग्राः सहमांस् तथाभिवेशानां वितीयदधिहानाष्टकविदम् अमुस्मिन् प्रत्येकं प्रविचरति देवस्तुतिरपि प्रियायास्मै घाम्ने प्रविहितनमस्योऽस्मि भवते नमो निधिष्ठाय प्रियदलविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमयिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनरविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः बहुदरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वदीप्तौ मृडाय नमो नमः ब्रह्मसुपदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतचेतः क्लेशवश्यं क्वचेदं क्वचतवरुणश्रीमो लक्ष्मी सस्वदन्ति इति चकितममन्दी प्रत्यभां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् सज्जनं सिन्धुपात्रे सुरतरुवनशाखा लेखनी पत्रमुर्वी
लिखत यदि गृहीत्वा शारदा सर्वकालं तदपि तव पुराणं मीशपारं नयाति असुरसुरमुनित्रैरच्युरञ्चितस्य ऋतुमौले गतिति गुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणपरिष्ठः पुष्पदन्ता विधानो रुचिरबलभृत्यैः स्तोत्रमेतच्चकार आहारहर्णवद्यं भूतटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरास्तुतिः अघोरान्नापरो स्थितो नास्ति तत्त्वं गुरोवरं दीक्षादानं तपस्तीर्थं ज्ञानं यागादिया क्रिया महिम्नास्तव पाठस्य कलां नारहन्ति षोडशी कुसुमदसननामा सर्वगन्धर्वराजः शिशुशशिधरमूले देवदेवस्य दासः सखलु निजमहिम्नो भ्रष्ट एवास्य दोषात् स्तवननिजमकादशी दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेता व्रजति शिवसमीपे किन्नरैः स्तूयमानः स्तवनमिदममोघं पुष्पदन्ताप्रणीतम् आत्माप्तमिदं स्तोत्रं पुण्यं गन्धर्वभासितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः शिवतत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरे